प्रिय भक्तों, धार्मिक मान्यता है कि भगवान गणेश की पूजा अर्चना करने के बाद यदि किसी कार्य की शुरुआत की जाए तो वो बिना किसी विघ्न के पूरे हो जाते हैं। यदि पूरी श्रद्धा और विश्वास के साथ भगवान गणेश जी की पूजा की जाए तो जीवन की परेशानियों और समस्याओं का समाधान हो जाता है। इसके अलावा गणेश जी की पूजा के दौरान कई प्रकार के मंत्रों का जाप किया जाता है, जिससे भक्तों की सभी प्रकार की मनोकामनाएं पूरी होती है। कृपया हमारे चैनल ONS MMS को लाइक, सब्सक्राइब करें। धन्यवाद। ऐसे में चलिए आज जानते हैं बुधवार के दिन भगवान गणेश की पूजा के दौरान किन मंत्रों का जाप करना चाहिए। एक, विघ्नहर्ता भगवान गणेश को प्रसन्न करना चाहते हैं। ये मंत्र जितना सरल है उतना ही प्रभावशाली भी। मान्यता है कि ये मंत्र इतना ज्यादा प्रभावशाली है कि कोई भी कार्य शुरू करने से पूर्व इस मंत्र का जाप करने से आपका कार्य बिना किसी बाधा के पूरा हो जाएगा। मंत्र श्रवण करें। वक्रतुंड महाकाय सूर्यकोटि समप्रभ, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुंड महाकाय सूर्यकोटि समप्रभ, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुंड महाकाय सूर्यकोटि समप्रभ, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। दो, यदि आपके जीवन में परेशानियों ने घर कर लिया है और आप उन सब समस्याओं से छुटकारा चाहते हैं तो इस मंत्र का जाप करें। मान्यता के अनुसार गणेश जी का ये मंत्र इतना चमत्कारी है कि इसके जाप से जीवन में आने वाली सभी बाधाएं और परेशानियां दूर होती हैं। मंत्र श्रवण करें। गं गणपतये नमः, गं गणपतये नमः, गं गणपतये नमः। 3, यदि आपकी कुंडली में ग्रह दोष है तो प्रत्येक बुधवार को 11 बार इस मंत्र का जाप करें। इस मंत्र में भगवान गणेश के 12 नामों का जाप किया जाता है। मान्यता है यदि आप इस मंत्र का जाप किसी मंदिर में भगवान गणेश के सामने बैठकर करेंगे तो गणेश की कृपा से आपको शुभ फल की प्राप्ति होगी। मैं 11 बार मंत्र पाठ करती हूँ और आप मंत्र श्रवण करें। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः, धूम्रवर्णो भालचंद्रो दशमस्तु विनायक, गणपतिर्हस्तिमुखो द्वादशारे यजेद्गणम्। गणपूज्यो वक्रतुंड एकदंष्ट्री त्र्यंबक, नीलग्रीवो लंबोदरो विकटो विघ्नराजः। धूम्रवर्णो भालचंद्रो दशमस्तु विनायक। गणपति हस्तमुखो द्वादशारे यजेद गणः। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक। नीलग्रीवो लंबोदरो विकटो विघ्नराजः। धूम्रवर्णो भालचंद्रो दशमस्तु विनायक। गणपति हस्तमुखो द्वादशारे यजेद गणः। 4 यदि आपका काम बनते बनते बिगड़ जाता है तो इस मंत्र का जाप करें। ये मंत्र आपके सभी बिगड़े हुए कार्य को पूर्ण करेंगे। वहीं यदि आपको मेहनत करने के बाद भी मंजिल नहीं मिल रही है तो इस मंत्र का कम से कम 21 बार जाप करें। मैं 21 बार मंत्र पाठ करती हूँ और आप मंत्र श्रवण करें। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। ऐसे में चलिए आज जानते हैं बुधवार के दिन भगवान गणेश की पूजा के दौरान किन मंत्रों का जाप करना चाहिए। एक विघ्नहर्ता भगवान गणेश को प्रसन्न करना चाहते हैं। ये मंत्र जितना सरल है उतना ही प्रभावशाली भी। मान्यता है कि ये मंत्र इतना ज्यादा प्रभावशाली है कि कोई भी कार्य शुरू करने से पूर्व इस मंत्र का जाप करने से आपका कार्य बिना किसी बाधा के पूरा हो जाएगा। मंत्र श्रवण करें। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। वक्रतुंड महाकाय सूर्यकोटि समप्रभ। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। 2 यदि आपके जीवन में परेशानियों ने घर कर लिया है और आप उन सब समस्याओं से छुटकारा चाहते हैं तो इस मंत्र का जाप करें। मान्यता के अनुसार गणेश जी का ये मंत्र इतना चमत्कारी है कि इसके जाप से जीवन में आने वाली सभी बाधाएं और परेशानियां दूर होती हैं। मंत्र श्रवण करें। गं गणपते नमः, गं गणपते नमः, गं गणपते नमः। 3 यदि आपकी कुंडली में ग्रह दोष है तो प्रत्येक बुधवार को 11 बार इस मंत्र का जाप करें। इस मंत्र में भगवान गणेश के 12 नामों का जाप किया जाता है। मान्यता है यदि आप इस मंत्र का जाप किसी मंदिर में भगवान गणेश के सामने बैठकर करेंगे तो गणेश की कृपा से आपको शुभ फल की प्राप्ति होगी। मैं 11 बार मंत्र पाठ करती हूँ और आप मंत्र श्रवण करें। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। गणपूज्यो वक्रतुंड एकदंत श्री त्र्यंबक नीलग्रीवो लंबोदरो विकटो विघ्नराजक धूम्रवर्णो भालचंद्रो दशमस्तु विनायक गणपति हस्तमुखो द्वादशारे यजेद गणम। 4 यदि आपका काम बनते बनते बिगड़ जाता है तो इस मंत्र का जाप करें। ये मंत्र आपके सभी बिगड़े हुए कार्य को पूर्ण करेंगे। वहीं यदि आपको मेहनत करने के बाद भी मंजिल नहीं मिल रही है तो इस मंत्र का कम से कम 21 बार जाप करें। मैं 21 बार मंत्र पाठ करती हूँ और आप मंत्र श्रवण करें। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धि प्रदीपाय सुराधिपाय नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। त्रयीमयाय अखिल बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय। नित्याय सत्याय च नित्य बुद्धि नित्य निरीहाय नमोस्तु नित्यम। आपको यह जानकारी कैसी लगी हमें कमेंट करके अवश्य बताएं। धन्यवाद।